जयति चेदिकम् जन्मना व्रजा श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां दिक्षु तावका त्वयि धृता सव त्वां विचिन्वते शरदुदाश्रये साधु जातसा सरसिजोधरा श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरधनिघ्नतो नेह किं वधा विषजलाप्यया व्यालरक्षसा वर्षमारुता वैद्युतानला वृषमयात्मजा विश्वतो भया ऋषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवा अखिलदेहिना अन्तरात्मदृक् विकनसार्तितो विश्वगुप्तये सखौ देवा सात्वतां कुले विरचिता भयं वृष्णिदूर्यते चरणमीयुषा संस्मृतेर्भया करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकराग्रहं व्रजजनातिहन् वीरयोषिता निजजनस्मया ध्वंसनास्मिता भज सखे भवा किङ्करीस्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु ना कृन्दिरुच्छया मधुरया गिरा वल्गुवाक्यया मनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यते अदरसीधुना प्याययस्वना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ये भूरिदा जना प्रहसितं प्रिया प्रेमवीक्षणं। विहरणं चैते ध्यानमङ्गलम्। रहसि संविदो यार्धि स्पृशा कुहकनो मना शोभयन्ति चलसि यद्व्रजा चारयन् पशु नलिन सुन्दरं नाथ ते पदम्। श्रीलतृणाङ्कुरे सीदतीतिना कलिलतां मना कान्त गच्छति दिनपरीक्षये नीलकुन्तले वनराननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहो मनसि नास्मरं वीरयच्छसि। प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनास्तने अर्पयादिहन्। सुरतवर्धनं शोकनाशनं स्वरति वेणुना सुष्ठुचुम्बितम्। इतररागविस्मारणं नृणा वितरवीरन ते दरामृतम्। अटति यद्भवान् अहनिकाननं त्रुटियुगायते वामपश्यता। कुटिलकुन्तलं श्रीमुखां च ते जड उदीक्षता पक्ष्मकृद्दुष्टा। पतिसुतान्वया भ्रातृबान्धवा अतिविलम्ब्यते अच्युतागता। गतिविदस्तवो गीतमोहिता कितवयोषिता कस्त्यजेनिषि। रहसि संविदं वीक्षयोदयं प्रहसिताननं प्रेमवीक्षणं। बृहदुरः श्रियो वीक्ष्यदामते मुहरति स्पृहा मुह्यते मना। व्रजवनौकसा व्यक्तिरङ्गते विजनहन्त्यलं विश्वमङ्गलम्। त्यजमनाक्षन त्वत्स्पृहात्मना स्वजनरुद्रुजा यन्निषूदनं। यत्ते सुजातचरणं बुरुहं स्तनेषु भीताशने प्रियदधीमहि कर्कशेषु। तेनाटविमटसि तद्व्यथतेन किं स्वे कूर्पादिभिर्भ्रमति दीर्भवदायुषं नः। नवनीरदनिन्दितकान्तिधर रससागर नागर भूपवर। शुभवङ्किमचारुशिखण्डशिखं भज कृष्णनिधिं व्रजराजसुतं। भ्रुविशङ्कितवङ्किमशक्रधनुं मुखचन्द्रविनिन्दितकोटिविधि मृदुमन्दसुहास्यसुभाष्ययुतं भज कृष्णनिधिं व्रज राजसुतं। सुविकम्पदनङ्गसदङ्गधर व्रजवासि मनोहर वेशकर वृषलाञ्छितनीलसरोजदृशं भज कृष्णनिधिं व्रजराजसुतम्। अलकावलिमण्डितबालतटं श्रुतिडोलितमाकरकुण्डलकं कटिवेष्टितपीतपटं सुदटं भज कृष्णनिधिं व्रजराजसुतं। कलनूपुरराजितचारुपदं मणिरञ्जितगञ्जितभृङ्गमदं ध्वजवज्रझषाङ्कितपादयुगं भज कृष्णनिधिं व्रजराजसुतं। वृषचन्दनचर्चितचारुतनं मणिकौस्तुभगर्हितभानुतनं व्रजबालशिरोमणिरूपधृतं भज कृष्णनिधिं व्रजराजसुतं। सुरवृन्द सुवन्द्यमुकुन्दहरिं सुरनाथ शिरोमणि सर्वगुरु गिरिधारि मुरारि पुरारि परं भज कृष्णनिधिं व्रजराजसुतं। वृषभानुसुतं वरकेलिपरं रसराजशिरोमणिवेषधरं जगदीश्वरमीश्वरमीड्यवरं भज कृष्णनिधिं व्रजराजसुतम्। सुचारुवक्त्रमण्डलं सुकर्णरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं। नमामि नन्दनन्दनं नमामि नन्दनन्दनं नमामि नन्दनन्दनं नमामि नन्दनन्दनं। सुदीर्घनेत्रपङ्कजं शिखीशिखण्डमूर्धजं अनङ्गकोटिमोहनं नमामि नन्दनन्दनं। सुनासिकाग्रमौक्तिकं स्वच्छन्ददन्तपङ्क्तिकं नवाम्बुदाङ्गचेकनं नमामि नन्दनन्दनं। करेण वेणुरर्जितं गतिकरीन्द्रगर्जितं दुकूलपीतशोभनं नमामि नन्दनन्दनं। त्रिभङ्गदेहसुन्दरं नखाद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं। सुगन्धनङ्गसौरभम् उरुविराजिकौस्तुभं स्फुरच्छ्रीवत्सलाक्षणं नमामि नन्दनन्दनं। वृन्दावनासुनागरं विलासरासमनोहरं। मासनुगवाससं सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनं। व्रजाङ्गणासुनायकं सदा सुखप्रदायकं जगन्मना प्रलोभनं नमामि नन्दनन्दनं। श्रीनन्दनन्दनाष्टकं पठेद्य श्रद्धयान्वितः तरेद्भवाब्धिं दुस्तरं लभेत्तदङ्घ्रियोग्मकं नमामि नन्दनन्दनं नमामि नन्दनन्दनं नमामि नन्दनन्दनं नमामि नन्दनन्दनं। ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्द सर्वकारणकारणम् चिन्तामणिप्रकरसद्मसुकल्पवृक्षा लक्षावृतेषु सुरवीरविपालयन्तं लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुं क्वणन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासं श्यामं त्रिभङ्गललितं नियताप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादि अनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि। पन्तस्तु कोटिशतवत्सरसम्प्रगम्यो वायोरतापि मनसो मुनिपुङ्गमानं सोऽप्यस्ति यत्प्रपदशून्यमचिन्त्यतत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषः सुक्तेर्यमेव निगमप्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिस्तावीर्य एव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्ता सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णा स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्या प्रभा प्रभवतो जगदण्डकोटि कोटीष्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्म निष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया मनःसु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामसुतेषु तेषु ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेखा छायेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा तद्विकारविशेषयोगा संजायते न हि तथा पृथगस्ति हेतुः यः शम्भुतामपि तथा समुपैति कार्या गोविन्दमादिपुरुषं तमहं भजामि। दीपाशिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्ताद् एव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। यः कारणार्णवजले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परं स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिःश्वसितकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथः विष्णुर्महांस हि यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। भास्वान् यथाश्मशकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगं विनिधाय कुम्भा द्वन्द्वे प्रणामसमये स गणाधिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्मही गगणमम्बुमरुदिशश्च कालास्तथात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं भजामि। यच्चक्षुरे सविता सकलाग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोतपापनिचया श्रुतयास्तपांसि ब्रह्मादिकीटपतगावदयश्च जीवः। यद्दत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि। यस्त्विन्द्रगोपमतवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति। कर्माणि निर्दहति किन्तु च भक्तिभाजं गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहजप्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिन्त्य तस्य सदृशीं तनमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रियः कान्तः कान्ता परमपुरुषा कल्पतरवो ध्रुमा भूमिश्चिन्तामणिगणमयीतोऽयममृतं कथागानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तदास्वाद्यमपि च स यत्राखिराब्धि स्रवति सूर्यवीर्यश्च सुमः निमेषाद्राख्यो वा व्रजति न हि यत्रापि समयः। भजे श्वेतद्वीपं तमहमिह गोलोकमिति यं विदन्तस्ते सन्ताशितिविरलचाराः कतिपये। श्री ब्रह्म संहिता की, श्री राधा वृंदावन बिहारी लाल की।